ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಶುಕ್ರವಾರದ ಈ ದಿನ ನಾವು ಶ್ರೀ ಶುಕ್ರದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಶುಕ್ರವಾರದಂದು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಆಯುಷ್ಯ ವೃದ್ಧಿಯಾಗುತ್ತದೆ. ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿ ನಮ್ಮ ಮನೆಯಲ್ಲೇ ನೆಲೆಸುತ್ತಾರೆ. ಜೀವನ ಅಮೃತದ ರೀತಿಯಾಗುತ್ತದೆ. ಅಪಾರ ಧನ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಸುಖ, ಸಂತೋಷ ಮತ್ತು ಶಾಂತಿ ದೊರೆಯುತ್ತದೆ. ಸಂತಾನ ಭಾಗ್ಯ ಲಭಿಸುತ್ತದೆ ಮತ್ತು ದುಷ್ಟಾರಿಷ್ಟಗಳು ನಾಶವಾಗುತ್ತವೆ. ಈ ಮಂತ್ರವು ನಮಗೆ ಸ್ಕಂದ ಪುರಾಣದಲ್ಲಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಕನಿಷ್ಠ ಪಕ್ಷ 8 ಶುಕ್ರವಾರವಾದರೂ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವರಲ್ಲಿ ಯಾರು ದತ್ತಾತ್ರೇಯ ಗುರುಗಳ ಸಹೋದರರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ದೂರ್ವಾಸ ಮುನಿಗಳು. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮಹಾದೇವ ಶಿವ. ಮಹಾದೇವ ಶಿವ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರ್ಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡ್ವ. ಶುಕ್ರವಾರದ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ ಇಂದುವಾರ, ಬಿ ಕುಜವಾರ, ಸಿ ಬೃಹಸ್ಪತಿವಾರ, ಡಿ ಭೃಗುವಾರ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶುಕ್ರಗ್ರಹ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಶುಕ್ರದೇವಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मीवसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत्। आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्। भार्गवः करुणाः सिन्धुर्ज्ञानगम्यः सुतप्रदः। शुक्रस्येतानि नामानि शुक्रं स्मृत्वा तु यः पठेत् आयुर्धनं सुखं पुत्रं लक्ष्मी वसतिमुत्तमाम्।